यच्चैनं मन्यते हतम् उभौतौ न विजानितो नायम् हन्ति न हन्यते न जायते म्रियते कदाचिन्नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येन मजमव्ययम् कथं स पुरुषः पार्थकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नरानि गृह्याति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नरानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो शोष एव च नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः यच्चैनं मन्यते हतम् उभौतौ न विजानितो नायम् हन्ति न हन्यते न जायते चिन्नायम् भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयम् पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येन मजमव्ययम् कथं स पुरुषः पार्थकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नरानि गृह्याति नरोपराणि
तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः येनं वेति हन्तारं यच्छैनं मन्यते शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येन मजमव्ययम् कथं स पुरुषः पार्थकं घातयति हन्तिकम् वासांसि जीर्णानि यथा विहाय नवानि गृह्याति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न शोषयति मारुतः अच्छेद्यो नित्यः सर्वगतः स्थाणुरचलोऽयं सनातनः।